इदं न मम। ॐ भूर्भुवः स्वः तस्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्र इदं न मम। ହାତକୁ ଯୋଡ଼ିଥିବ, ଶ୍ୱାସ ସମୟରେ ଏମିତି ଭାବରେ ଗଢ଼ିଦେବ। ଭାବନା କରିବ, ମୋ ଭିତରେ ଥିବା ସମସ୍ତ କାମ, କ୍ରୋଧ, ଲୋଭ, ମୋହ, ଅହଙ୍କାର ସବୁ ଶ୍ୱାସ ସହିତ ପଳେଇ ଯାଉଛି। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् स्वाहा। इदं गायत्र इदं न मम। ॐ भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्।